नमस्ते प्रिय प्रेक्षकाः समृद्धिवार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरलविधानसभायां सन्दर्शकसम्मर्दं निरोद्धुम् आगामिनि समारोहात् प्रभृति प्रायोगिकनियन्त्रणानि करिष्यन्ति इति विधानसभावक्ता श्री तिरुवञ्जूर् राधाकृष्ण महोदयः प्रस्तौति स्म। सन्दर्शकसम्मर्दहेतुना मतदाने समयकृत्यतां पालयितुम् अप्रभवः अभवत् इति मन्त्रिणः श्री शिबु बेबी जोन् महोदयस्य परिवेदनस्य पश्चात्तले एव ईदृशनिर्णयः वक्ता करोति स्म। विधानसभामण्डले सन्दर्शकानाम् अनियन्त्रितसम्मर्दहेतोः जनप्रतिनिधीनां मन्त्रिणां च कर्तव्यनिर्वहणे स्थगनं भविष्यतीति पश्चात्तले एव एषः निर्णयः। विधानसभायां च गौरवविषयाणां चर्चायां सभाङ्गानाम् इतस्ततः पर्यटनविषये च सः स्वस्य असन्तुष्टिं प्राकटयत् च। क्रूड् आयिल् तैलस्य मूल्यवर्धने सति सञ्जात इन्धनवित्तप्रतिसन्धिं परिहर्तुम् 8 केन्द्रसार्वजनीनसङ्घानां संविभागविक्रयार्थं केन्द्रसर्वकारः पद्धतिम् आविष्करोति। भारतराष्ट्रस्य बृहत्तमसार्वजनीनसङ्घस्य LIC ऑफ इंडिया प्रभृति सार्वजनीनसङ्घानां संविभागविक्रयद्वारा एव धनमूल्यसमाहरणं करोति। एतेषां सङ्घानां संविभागविक्रयद्वारा 80,000 कोटि रूप्यकाणां समाहारः एव सर्वकारः पद्धतिम् आविष्करोति। अत्रान्तरे सार्वजनीनसङ्घानां संविभागविक्रयः विपण्यां निक्षेपकानाम् आत्मविश्वासं प्रातिकूल्यरूपेण वर्धिष्यति इति च संविभागविपणिज्ञानिनः सूचनां कुर्वन्ति च। धन्यवादः।